एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ यजमानस्य अमी शैलेश सम्पत्नामधेयस्य भारद्वाजगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य मेषराशौ जातस्य भरणिनक्षत्रे स्मिता शैलेश सम्पत्नामधेयस्य भारद्वाजगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य शैलेश नरेन्द्र सम्पत्नामधेयस्य भारद्वाजगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य रूपा केतन अशार नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य उषा जोशी नामधेयस्य कौशिक गोत्रोत्पन्नस्य मीनाक्षी नाम्न्यः गर्ग गोत्रोत्पन्नस्य नरसिंह शास्त्री नामधेयस्य कौशिक गोत्रोत्पन्नस्य स्वाति नक्षत्रे तुलाराशौ जातस्य पद्माराव नामधेयस्य काश्यपस्य गोत्रोत्पन्नस्य बीवी राव नामधेयस्य वरुणराव नामधेयस्य श्रुतिराव नामधेयस्य सन्तोष नामधेयस्य गण्डु भगत कुमार नामधेयस्य कमल कामण्डल गोत्रोत्पन्नस्य गड्डिपल्ली चाणक्य नामधेयस्य श्रीदेवी सी एल् नामधेयस्य काश्यपगोत्रोत्पन्नस्य श्रीवत्समूर्ति बि एल् नामधेयस्य एच् जि पीताम्बर कृष्णदास नामधेयस्य पीताम्बर कृष्णगोत्रोत्पन्नस्य एच् जि अजितेश्वर मुकुन्ददास नामधेयस्य अच्युतगोत्रोत्पन्नस्य स्मिता शुक्ल नामधेयस्य कौशलगोत्रोत्पन्नस्य देवांशु शर्मा नामधेयस्य कौशलगोत्रोत्पन्नस्य तमाल अच्युतदास नामधेयस्य अत्र गोत्रोत्पन्नस्य साक्षी नाम्न्यः काश्यपगोत्रोत्पन्नस्य मितापल नामधेयस्य पूर्व गोत्रोत्पन्नस्य रमेश कुमार शुक्ल नामधेयस्य गर्ग गोत्रोत्पन्नस्य गरिमा शुक्ल नामधेयस्य अव्यांश शुक्ल नामधेयस्य अवीश अनायिषा शुक्ल नामधेयस्य एम जी नरेश चंद्र नामधेयस्य श्रीवत्स गोत्रोत्पन्नस्य साई नामधेयस्य पलाद्रि गोत्रोत्पन्नस्य श्रीश नामधेयस्य निखिता नाम्न्यः साई नितिन नामधेयस्य विघ्नेश रामकृष्ण नामधेयस्य कौशिक गोत्रोत्पन्नस्य बाबूराव नामधेयस्य अत्रेस गोत्रोत्पन्नस्य मेहर शर्वाणी नामधेयस्य नागकल्याण नामधेयस्य मेहर मन्वित नामधेयस्य रामेशं नामधेयस्य सत्यनारायणमूर्ति नामधेयस्य नयन मस्काई नामधेयस्य काश्यपगोत्रोत्पन्नस्य सुनीता तल्लारी नामधेयस्य विष्णुगोत्रोत्पन्नस्य रोहित गिरिकृष्ण गिरीश रोहित गिरीक्षित तल्लारी नामधेयस्य श्रीकान्त बण्ड नामधेयस्य अग्निवंश गोत्रोत्पन्नस्य अग्निवेशस गोत्रोत्पन्नस्य वेङ्कटेश जोशी नामधेयस्य श्रीवत्स गोत्रोत्पन्नस्य यशनायक नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य भारद्वाज कोर्णी नामधेयस्य जनकल गोत्रोत्पन्नस्य प्रसिद्ध नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य आत्मप्रकाश नामधेयस्य मैरौ दीप्ति प्रेमसागर नामधेयस्य सनातन गोत्रोत्पन्नस्य श्रीनिवास संवेदं नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य हरिप्रिया वेदान्तं नामधेयस्य कृष्णस्तुति संवेदं नामधेयस्य सरडकृति शारदा कृति नामधेयस्य समवेदं नामधेयस्य प्रदीप रेड्डी नामधेयस्य संड्रकट्टे गोत्रोत्पन्नस्य सिन्धुप्रिया नाम्न्याः वेङ्कटनारायण रेड्डी नामधेयस्य भाग्यलक्ष्मी नाम्न्याः मिहिरा रेड्डी नामधेयस्य वेङ्कटनित्यरेड्डी नामधेयस्य पृथ्वीशनाथ नामधेयस्य शिवगोत्रोत्पन्नस्य दिनेश कुमार नामधेयस्य दिनेश कुमार कुण्डुगारी नामधेयस्य विष्णुगोत्रोत्पन्नस्य आश्लेषधर कर्कराशो राजेश कुण्डुगारी नामधेयस्य विष्णुगोत्रोत्पन्नस्य तुला राशो जातस्य चित्ता नक्षत्रे राधिका कुण्डुगारी नामधेयस्य सिद्लुङ्गरी नामधेयस्य सिद्धुलुग्री नामधेयस्य पूर्वाषाढ धनुर्राशो जातस्य दिनेश कुमार कुण्डुगारी नामधेयस्य विष्णुगोत्रोत्पन्नस्य आश्लेषधर कर्कराशो जातस्य प्रणथनाथन् प्रणन्त नारायणन् नामधेयस्य काश्यपगोत्रोत्पन्नस्य रामकृष्णन् नामधेयस्य प्रिया नाम्न्याः अङ्किता अर्चिता नाम्न्याः सुमन् लता नाम्न्याः भारद्वाजगोत्रोत्पन्नस्य लक्ष्मी नाम्न्याः रागिचेट्टु गोत्रोत्पन्नस्य जयलक्ष्मी गोदावर्ति नामधेयस्य वसिष्ठगोत्रोत्पन्नस्य श्रीनिवासराजु नामधेयस्य गोदावर्ति नामधेयस्य शालिनी गोदावर्ति नामधेयस्य साई मनीष वर्मा नामधेयस्य गोदावर्ति नामधेयस्य राहुल विश्वास नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य सुप्रवा विश्वास नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य शरण्या विश्वास नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य मातिनी नाम्न्याः मान्यूडि महर्षि गोत्रोत्पन्नस्य हेमन्त विस्समेषट्टि नामधेयस्य पडगशिल गोत्रोत्पन्नस्य सुलोचना नाम्न्यः कोण्डिन गोत्रोत्पन्नस्य पूजा तारामा नाम्न्याः अच्युत गोत्रोत्पन्नस्य ए आर्। पार्थसारथि नामधेयस्य कौण्डिन्यगोत्रोत्पन्नस्य श्रीविद्यानाम्न्यः कौण्डिन्यगोत्रोत्पन्नस्य राजेन्द्र रञ्जिता जनार्दन शेट्टिगार् नामधेयस्य काश्यपगोत्रोत्पन्नस्य सत्याधि नामधेयस्य गौतमस्य गोत्रोत्पन्नस्य विजया सावित्री नाम्न्याः विशाल विठ्ठल हरपाडे नामधेयस्य हरपळे नामधेयस्य गौतमगोत्रोत्पन्नस्य मनोज मौर्य नामधेयस्य रीना मौर्य नामधेयस्य मानसी मौर्य नामधेयस्य निधि मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य विक्रम राघव कक्कर् नामधेयस्य वत्स गोत्रोत्पन्नस्य सुपर्ण श्रीरिष नायक नामधेयस्य पिपोडे गोत्रोत्पन्नस्य भाविन् एम जोशी नामधेयस्य शाण्डिल्य गोत्रोत्पन्नस्य हंस मनसुखलाल जोशी नामधेयस्य अल्फा एम जोशी नामधेयस्य दक्ष आशिष गाडोया गोत्रो नामधेयस्य विवेक विश्ववर्षि नामधेयस्य काश्यपगोत्रोत्पन्नस्य प्रसीद शङ्करन् कुट्टी नामधेयस्य प्रमीळा शङ्करन् कुट्टी नामधेयस्य धीरज नामधेयस्य दुडिय गोत्रोत्पन्नस्य सत्यनारायण नामधेयस्य काश्यपगोत्रोत्पन्नस्य अनसूय नामधेयस्य काश्यपगोत्रोत्पन्नस्य ॐ वेणुगोपाल नामधेयस्य काश्यपगोत्रोत्पन्नस्य वीणानाम्न्यः काश्यपगोत्रोत्पन्नस्य गानवीनाम्न्यः काश्यपगोत्रोत्पन्नस्य सुमतीनाम्न्यः पराशरगोत्रोत्पन्नस्य रोहित दीपक मध्याह्न नामधेयस्य काश्यपगोत्रोत्पन्नस्य PGNP Srinivas नामधेयस्य वेल्लिवेट्लगोत्रोत्पन्नस्य ॐ मधुसूरी नामधेयस्य वसिष्ठगोत्रोत्पन्नस्य यजमानस्य सह कुटुम्बस्य क्षेमस्थैर्य विजय जय शुभाभय आयुष्य आनंद आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्म अर्थ काममोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं कृतपूजा संपूर्ण फलप्राप्त्यर्थं विशेषतः लक्ष्मी नरसिंहस्वामी मूलमंत्र हवन ॐ तथा च ओम श्री सूक्त हवन संपूर्ण फल प्राप्त्यर्थं लक्ष्मी नरसिंहस्वामी प्रीत्यर्थं यथाशक्ति यथा ज्ञानेन पूजाराधनं करिष्ये। पृष्ठायां पुण्यायां पुण्यकाले महापुण्य शुभतिथौ यजमानस्य अंजन कुमार दास नामधेयस्य मौद्गल्य गोत्रोत्पन्नस्य पुष्पवल्लेटी नामधेयस्य शिवगोत्रोत्पन्नस्य पुनर्वसु नक्षत्रे तमाल अच्युतदास नामधेयस्य त्रिगोत्रोत्पन्नस्य साई कृष्ण नामधेयस्य मौद्गल्यस्य गोत्रोत्पन्नस्य अमलेन्दुसेन नामधेयस्य अलिमन गोत्रोत्पन्नस्य अजितासेन नामधेयस्य अलिमन गोत्रोत्पन्नस्य अमलेन्दुसेन नामधेयस्य अलिमन गोत्रोत्पन्नस्य भीमाल कुमार दास नामधेयस्य मौद्गल्यस्य गोत्रोत्पन्नस्य गोपाल कृष्ण नामधेयस्य विष्णु गोत्रोत्पन्नस्य पूसम नक्षत्रे गंजन किशोर नामधेयस्य तेज नारायण नागराज नामधेयस्य शिवगोत्रोत्पन्नस्य माधुरी कश्यप नामधेयस्य काश्यप गोत्रोत्पन्नस्य ब्रिजेश योगेश सलूजा नामधेयस्य काश्यप गोत्रोत्पन्नस्य योगेश सलूजा नामधेयस्य काश्यप गोत्रोत्पन्नस्य शोभना निकम नामधेयस्य पराशर गोत्रोत्पन्नस्य पूजा रोहित सक्सेना नामधेयस्य काश्यप गोत्रोत्पन्नस्य निरंजन नामधेयस्य पिंचुली गोत्रोत्पन्नस्य शिवी सुहानी नामधेयस्य गर्ग गोत्रोत्पन्नस्य राजेंद्र पटनकर नामधेयस्य देवाल गोत्रोत्पन्नस्य श्रीपादराव चिदानंद रेवणकर नामधेयस्य सुरेंद्र कुमार नामधेयस्य काश्यप गोत्रोत्पन्नस्य सुरेंद्र कुमार कैटन नामधेयस्य गर्ग गोत्रोत्पन्नस्य प्रभात गुप्त नामधेयस्य माधुरी गुप्त नामधेयस्य गर्ग अग्रवाल गोत्रोत्पन्नस्य नैनी भूर्मन् नामधेयस्य काश्यप गोत्रोत्पन्नस्य रेणु शर्मा नामधेयस्य चंद्रलेखा नामधेयस्य मोद्गले गोत्रोत्पन्नस्य मेघा शर्मा नामधेयस्य मोद्गले गोत्रोत्पन्नस्य अमैरा बुधवार शर्मा नामधेयस्य मोद्गले गोत्रोत्पन्नस्य अमैरा बुधवार शर्मा नामधेयस्य मोद्गले गोत्रोत्पन्नस्य मेघा शर्मा नामधेयस्य मोद्गल गोत्रोत्पन्नस्य अभिषेक बुधवार नामधेयस्य मोद्गले गोत्रोत्पन्नस्य संजीव नाम शर्मा नामधेयस्य मोद्गले गोत्रोत्पन्नस्य ॐ सुशांत सुरभ नामधेयस्य काश्यप गोत्रोत्पन्नस्य रेणुका सिन्हा नामधेयस्य काश्यप गोत्रोत्पन्नस्य रवींद्र कुमार सिन्हा नामधेयस्य काश्यप गोत्रोत्पन्नस्य पूजा नाम्न्याः कौशिक गोत्रोत्पन्नस्य निखिल सौरभ नामधेयस्य काश्यप गोत्रोत्पन्नस्य निधि भारती नामधेयस्य काश्यप गोत्रोत्पन्नस्य रोहित नामधेयस्य काश्यप गोत्रोत्पन्नस्य पूर्वाभाद्र नक्षत्रे स्मिता नाम्न्यः चित्ता नक्षत्रे कन्या राशो जातस्य जयदीप सिप्पि नामधेयस्य काश्यप गोत्रोत्पन्नस्य परंज्योत नामधेयस्य कौर गोत्रोत्पन्नस्य विस्मात् कौर नामधेयस्य कौर गोत्रोत्पन्नस्य रोहित नामधेयस्य दीपक मध्याह्न नामधेयस्य ॐ। यजमानस्य जयदीप सिप्पि नामधेयस्य काश्यपगोत्रोत्पन्नस्य परमज्योत नामधेयस्य कौरगोत्रोत्पन्नस्य विस्मात् कौर नामधेयस्य कौरगोत्रोत्पन्नस्य रोहित दीपक मध्याह्न नामधेयस्य कृते मखिजानाम्न्याः काश्यपगोत्रोत्पन्नस्य गुञ्जन रोहित मध्याह्न नामधेयस्य काश्यपगोत्रोत्पन्नस्य वीणा मध्याह्न ओम गञ्जन मध्याह्न नामधेयस्य काश्यपगोत्रोत्पन्नस्य वीणादीपक मध्याह्न नामधेयस्य काश्यपगोत्रोत्पन्नस्य कपिल मखिजानाम्न्याः काश्यपगोत्रोत्पन्नस्य ओम कंठ कुब्चान्दनी नामधेयस्य काश्यपगोत्रोत्पन्नस्य सुब्रह्मण्य शर्मा नामधेयस्य मौद्गल्य गोत्रोत्पन्नस्य धनंजय तिवारी नामधेयस्य शाण्डिल्य गोत्रोत्पन्नस्य पंकज चौहान नामधेयस्य वत्स गोत्रोत्पन्नस्य विल्लला श्रीवत्स कौशिक नामधेयस्य श्रीवत्स गोत्रोत्पन्नस्य नरेन्द्र नामधेयस्य विपर्ल गोत्रोत्पन्नस्य ओम यजमानस्य साई सुदर्शन शेषु नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य हेमा दीपाशिका नाम्न्याः श्रीवत्स गोत्रोत्पन्नस्य हेमा दीपाशिका नाम्न्याः रमेश नामधेयस्य शंकर नामधेयस्य धनिष्ठा नक्षत्रे रम्या नाम्न्या उत्तरा नक्षत्रे सुब्रह्मण्य नामधेयस्य रोहिणी नक्षत्रे लक्ष्मी नाम्न्याः विलक्ष्मी नाम्न्याः श्रवणा नक्षत्रे मकर राशौ जातस्य कौशिक गोत्रोत्पन्नस्य कपिल अग्रवाल नामधेयस्य शेखर अग्रवाल नामधेयस्य सिंगल गोत्रोत्पन्नस्य कपिल अग्रवाल नामधेयस्य सिंगल गोत्रोत्पन्नस्य अश्वर्थ गुरुंट्ल नामधेयस्य हरितस गोत्रोत्पन्नस्य अनिता नाम्न्याः नैषोधम नामधेयस्य यजमानस्य भार्गवोर नामधेयस्य ऋषिल गोत्रोत्पन्नस्य भार्गव ऋषि नामधेयस्य अन्यजमानस्य ओम अनिता नैषधम नामधेयस्य अन्यजमानस्य रश्मिल गोरंट्ल नामधेयस्य तस्य सह कुटुम्बस्य यजमानस्य वरलक्ष्म्या ओम विवेक नामधेयस्य काश्यप गोत्रोत्पन्नस्य रश्मि नाम्न्यः गोरंट गोत्रोत्पन्नस्य यजमानस्य सह कुटुम्बस्य क्षेमस्थैर्य विजय जय शुभाभय आयुष्य आनंद ऐरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं लक्ष्मी नरसिंहस्वामी प्रीत्यर्थं यथायुक्ताजानेन पूजाराधनम् ओम श्री लक्ष्मी नरसिंहस्वामी विशेषतः ओम प्रदोषदिनस्य ओम नवनरसिंहस्वामी सिद्धमन्त्र हवनांगतया विहितं महालक्ष्मी पूजा हवनांगतया विहितं ओम पूजा हवनान्तरे ओम लक्ष्मी नरसिंहस्वामी प्रीत्यर्थं यथाशुत यथाज्ञानेन पूजाराधनं करिष्ये। ओम श्री गणेशाय नमः। श्री गुरुभ्यो नमः। ओम दीपमूले स्थितो ब्रह्म दीपमध्ये जनार्दन दीपाग्रे शंकर प्रोक्तो दीपज्योति नमोस्तुते। भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद् घोरात् दिव्यज्योति नमोस्तुते। उद्देप्यस्वजातवेदो पघ्नन्निररतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा। ओम साज्यं च वर्ति संयुक्तं वह्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः। उद्देप्यस्वजातवेदो पघ्नन्निररतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा। ओम उद्दीप्यस्वजातवेदो पघ्नन्निररतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा। दीपं दर्शयामि। दीपदेव्यै नमः। जलगन्धाद्युपचारपूजां समर्पयामि। ओम अथ आचम्य। ओम केशवाय नमः स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा। करं प्रक्षाल्य ओम प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम्। ओम आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुवरोम। ओम अथ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीम्। पूजयतस्त्रमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां गमनार्थं तु रक्षसाम् आदौ घण्टारवमृत्यं देवताह्वानलक्षणम् एष रक्षो हरश्रीमान् सर्वासुरविनाशनः अनेन घण्टामभ्यर्चा वादयेत्ता मनोहराम् देहो देवालयः प्रोक्तो देवो शिवः सदाशिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। अत भूशुद्धिः भूशुद्ध्यर्थं यागभूमिं गन्धाद्यैर्र्चये जपेत्। आसनदेवताभ्यो नमः जलगन्धाद्युपचारपूजां समर्पयामि। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ श्री लक्ष्मी नारायणाभ्यां नमः। श्री उमामहेश्वराभ्यां नमः। श्री वाणीहिरण्यगर्भाभ्यां नमः। श्री सीतारामाभ्यां नमः। श्री शशिपुरंदराभ्यां नमः। श्री अरुंधति वसिष्ठाभ्यां नमः। ॐ दुर्गायै नमः। ॐ गणपतये नमः। ॐ क्षेत्रपालाय नमः। ॐ वास्तुपुरुषाय नमः। ॐ मातृभ्यो नमः। ॐ पितृभ्यो नमः। ॐ गुरुभ्यो नमः। ॐ आचार्येभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामाधिदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। श्रीमद्भगवद्बोधायन आचार्येभ्यो नमः। पूजा प्रारंभकालः सुमुहूर्तमस्तु दिववन्तो ओब्रुवन्तो। पूजा प्रारंभकालः सुमुहूर्तो अस्तु। भगवतो महापुरुषस्य विष्णोः विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीरेः श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे श्रीमद्गोदावर्याः दक्षिणे तीरे श्रीरामक्षेत्रे दण्डकारण्ये सख्यपर्वते शालिवांशकाब्दे अस्मिन् वर्तमानकालव्यवहारिके विश्वावसुनाम संवत्सरस्य दक्षिणायने शरदृतौ कार्तीकमासे शुक्ले पक्षे अद्य ॐ त्रयोदशे चतुर्दश्यां तिथौ अद्य वासरः अद्य कुजवासरयुक्तायां शुभवारतिथि नक्षत्रयोकर्ण एवं निष्ठायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ यजमानस्य पूर्वोच्चरित संकल्पोक्त संपूर्ण शुभफल प्राप्त्यर्थं श्री लक्ष्मी नरसिंह स्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं स्थिर आरोग्य भाग्य प्राप्त्यर्थं यजमानस्य उद्योग क्षेत्रे व्यवहार क्षेत्रे उद्यम क्षेत्रे व्यापार क्षेत्रे कृषि क्षेत्रे दिने दिने अभिवृद्धि प्राप्त्यर्थं समस्त दुष्ट ग्रहचार दोष निवारणार्थं सकल कार्येषु विजय प्राप्त्यर्थं गृहे सुख शांति समृद्धि प्राप्त्यर्थं यजमानस्य उद्योग क्षेत्रे व्यवहार क्षेत्रे उद्यम क्षेत्रे व्यापार क्षेत्रे कृषि क्षेत्रे दिने दिने अभिवृद्धि प्राप्त्यर्थं समस्त दुष्ट ग्रहचार दोष निवारणार्थं श्री लक्ष्मी नरसिंहस्वामी संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं समस्त ऋण बाधा निःशेष परिहारार्थं लक्ष्मी अनुग्रह लक्ष्मी कृपा कटाक्ष सिद्ध्यर्थं उद्योग व्यवहार कार्येषु दिने दिने अभिवृद्धि प्राप्त्यर्थं श्री लक्ष्मी नरसिंहस्वामी प्रीत्यर्थं श्री लक्ष्मी नरसिंहस्वामी अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं ॐ नव नरसिंहस्वामी सिद्धमन्त्रेण हवनं तथा च महालक्ष्मी देवी अनुग्रह प्राप्त्यर्थं महालक्ष्मी मन्त्रेण हवनाख्यं कर्म करिष्ये। ॐ संकल्पिता ॐ पूजा मध्ये निर्विघ्नता सिद्ध्यर्थं महागणपति पूजाराधनं च करिष्ये। हस्ते पुष्पाक्षतान् गृहीत्वा महागणपतिं ध्यायेत्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनं श्रीमहागणपतये नमः। ॐ अवाहयामि स्थापयामि पूजयामि भूर्भुवस्सुरं श्रीमन्महागणपतये नमः। लं पृथिव्यात्मने नमः गन्धं कल्पयामि, हम आकाशात्मने नमः पुष्पं कल्पयामि, यं वायुवात्मने नमः धूपं कल्पयामि, रं तेजोमयात्मने नमः दीपं कल्पयामि, अमृतात्मने नमः नैवेद्यं कल्पयामि, पंचोपचार पूजां समर्पयामि। ॐ अथ षोडशोपचार पूजाराधनं करिष्ये। ध्यायामि ध्यानं समर्पयामि, आवाहयामि आसनं समर्पयामि, पादारविन्दयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आचमनं समर्पयामि। ॐ महागणपतये नमः। स्नानं समर्पयामि, स्नानानंतर पुनराचमनं समर्पयामि, वस्त्रं समर्पयामि, आभरणं समर्पयामि, गन्धं समर्पयामि, अक्षतां समर्पयामि, पुष्पाणि समर्पयामि। अथ नाम पूजाराधनं करिष्ये। ॐ सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लंबोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, बालचंद्राय नमः, गजाननाय नमः, श्रीमन्महागणपतये नमः। नाम पूजाराधनं समर्पयामि। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां। धूपोऽयं प्रतिगृह्यताम्। ॐ धूरसि धूर्वधूर्वन्तं धूर्वतं योऽस्मान् धूर्वतितं धूर्वयं वयं धूर्वामः। धूपम् आघ्रापयामि, धूपम् आघ्रापयामि, दीपं दर्शयामि, नैवेद्यं पुरतो निधाय अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। ॐ नैवेद्यार्थे पुरतस्थापित फलनैवेद्यं निवेदयामि स्वाहा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, कृपया प्रतिगृह्यतां। मध्ये पानीयं समर्पयामि, समर्पितनैवेद्यं विसर्जयामि। मुखवासनार्थे ताम्बूलं निवेदयामि, पूजा सम्पूर्णार्थे सुवर्णपुष्प दक्षिणां समर्पयामि। अथ मङ्गलनीराजनं करिष्ये। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्या नमति संपतत्रैर्द्या वा पृथिवी जनयन् देव एकः। ॐ कर्पूरमङ्गलनीराजनं समर्पयामि, देवता रक्षां शिरसा गृह्णामि। ॐ गणेश महाराज की जय। महागणपतये नमः। महागणपतये नमः। प्रार्थनं च करिष्ये। ॐ नमो नमो गणेशाय विघ्नेशाय नमो नमः, विनायकाय वैतुभ्यं विकृताय नमो नमः, महागणपतये नमः। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः, तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। ॐ अथ प्रार्थनं, ॐ प्रार्थनां समर्पयामि। मया कृतयावशक्ति पूजा आराधनेन विघ्नहर्ता श्रीमन्महागणपतिः प्रीयताम्। प्रसीद प्रसादान् देहे सुप्रसादः अस्तु। अथ क्षेत्रस्याधिपतिं प्रार्थयेत्। अथ क्षेत्रपालाय नमः। ॐ वास्तुपुरुषाय नमः। प्रार्थनां समर्पयामि। अथ कुलदेवताभ्यो नमः। प्रार्थनां समर्पयामि। श्रीलक्ष्मीनरसिंहाय नमः। प्रार्थनां समर्पयामि। ॐ श्री महालक्ष्मी देव्यै नमः। प्रार्थनां समर्पयामि। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्मः, तस्मै श्री गुरवे नमः। ॐ गुरवे नमः, गणेशाय नमः, क्षेत्रपालाय नमः, वास्तुपुरुषाय नमः। प्रार्थनां समर्पयामि। इदं फलं मया देव स्थापितं पुरतस्तव, तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। फलं समर्पयामि। ॐ शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं वृद्ध्यर्थम् अभ्युदयार्थं च ॐ स्वस्ति पुण्याह वाचनाख्यं कर्म करिष्ये। ॐ कलशस्य मुखे विष्णोः कण्ठे रुद्रसमाश्रितः, मूले तत्र सोब्रह्मा मध्ये मातृगणा स्मृताः, उक्षौ तु सागरा सर्वे सप्तद्वीपौ सुन्दरा, ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः, अङ्गैशयिता सर्वे कलशन्तु समाश्रिताः। अत्र गायत्री सावित्री शान्तिः पुष्टिगिरी तथा आयान्तु करिष्यमाणकार्यार्थं दुरितक्षयकारकाः सर्वे समुद्रासरितस्तीर्थानि जलदानदाः, गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी कलशेऽस्मिन् सन्निधिं कुरु। ॐ भूर्भुवस्वरोम् अस्मिन् कलशे अनयोः कलशयोः ॐ भूः वर्णम् आवाहयामि, ॐ भुवः वर्णम् आवाहयामि, ॐ सुवः वर्णम् आवाहयामि। भूर्भुवस्सुवः वरुणाय नमः। वरुणम् आवाहयामि, स्थापयामि, पूजयामि। वरुणाय नमः। लं पृथिव्यात्मने नमः। गन्धं कल्पयामि। हं आकाशात्मने नमः। पुष्पं कल्पयामि। यं वायुवात्मने नमः। धूपं कल्पयामि। रं तेजोमयात्मने नमः। दीपं कल्पयामि। अमृतात्मने नमः। नैवेद्यं कल्पयामि। पञ्चोपचारपूजां समर्पयामि। मया कृतया पूजा आराधनेन भगवान् वरुणः प्रीयताम्। पुनः कलशं सृष्ट्वा देवता भावयेत्। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी कलशेऽस्मिन् सन्निधिं कुरु। ॐ मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव इत्याशिषः प्रार्थयित्वा ब्राह्मणास्ते जलं ददाति। ॐ आपः शिवा आपः सन्तु, ॐ गन्धाः सुगन्धाः पान्तु, ॐ अक्षताः अस्तु अक्षतमरिष्टं च पुष्पाणि पान्तु, संश्रेयमस्तु, स्वस्ति दक्षिणाः पान्तु, बौधेयञ्चास्तु, पुण्यं वर्धताम्। ॐ यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभा शोभनाश्च प्रवर्तन्ते तमः ओंकारमादिं कृत्वा भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये। ॐ वाच्यताम्। ॐ इडादेवहूर्मनुर्यज्ञनिर्बृहस्पतिरुक्थामदानि शगुंसि षद्विश्वे देव सुओक्तवाचः पृथिवीमातर्मामाहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासुगुं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नुमदन्तु। ॐ मनः समाधीयताम्, समाहितमनसस्मः, प्रसीदन्तु भवन्तः, प्रसन्ना स्मः। ॐ शान्तिरस्तु। पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु शिवङ्करमस्तु कर्मसिद्धिरस्तु इष्टसम्पदस्तु पुत्रसम्पदस्तु सरस्वती सम्पदस्तु आहार आहार विवृद्धिरस्तु। ओम मह्यम सह कुटुंबिने महानुस्कुर्वाणाय आशीर्वचन भवेक्षमाणाय अद्य करिष्यमाण संकल्पित ओम ओम लक्ष्मी नरसिंहस्वामी हवन कर्मणः पुण्याहं भवन्तो ओब्रुवन्तो ओम पुण्याहं पुण्याहं भवन्तो ओब्रुवन्तो ओम पुण्याहं पुण्याहं भवन्तो ओब्रुवन्तो ओम पुण्याहं मह्यम सह कुटुंबिने महानुस्कुर्वाणाय आशीर्वचन अपेक्षमाणाय अद्य करिष्यमाण संकल्पित समस्त देवताराधन कर्मणः ओम स्वस्ति भवन्तो ओब्रुवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो ओब्रुवन्तो आयुष्मते स्वस्ति स्वस्ति भवन्तो ओब्रुवन्तो आयुष्मते स्वस्ति। ओम मह्यम सह कुटुंबिने महानुस्कुर्वाणाय आशीर्वचन अद्य करिष्यमाण संकल्पित समस्त देवताराधन कर्मणः ओम वृद्धिं भवन्तो ओब्रुवन्तो ओम वृद्ध्यतां वृद्धिं भवन्तो ओब्रुवन्तो ओम वृद्ध्यतां वृद्धिं भवन्तो ओब्रुवन्तो ओम वृद्ध्यतां। शुक्र अंगारक बुध बृहस्पति शनैश्चर राहु केतु सोम सहितादि सर्वे ग्रहाः प्रियन्तां सपरिवार श्री कुलदेवता अप्रियन्तां ग्रामादेवता अप्रियन्तां लक्ष्मी नरसिंहस्वामी प्रियतां अनाम्नातिषु प्रजापतिः प्रियतां शकुन निवृत्तान्तो आयुषद्रसो आयुषद्रसो सर्वग्रासकस्थितिमस्तु ईशान्यां बहिर्देशे अरिष्टनिरसनमस्तु यत् पापं तत् प्रतिहतमस्तु यत् श्रेयस्सस्तु उत्तरे क्रमनिविघ्नमस्तु उत्तरोत्तराः क्रिया शुभा समत्यन्तां तिथिकरण मुहूर्त नक्षत्र दिग्देवता अप्रियन्तां कलशजलम् अन्योन्यं सग्स्राव्य तज्जलं पात्रान्तरे निनीय तत्र हिरण्यं निधाय दर्भैः ओम प्रोक्षेयुः। ओम येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनेमहे इन्द्रस्सुनेते सहमा पुनातु सोमस्वस्त्यावरुण समीचा यमो राजा प्रवणाभिः पुनातु मा जातवेदामूर्जयन्त्या पुनातु। ओम भूः ओम भुवः ओम सुवः ओम यत्त्वगस्तिगतं पापं देहे तिष्ठति मामके प्राशनं पञ्चगव्यस्य दहत्वग्निर्वेन्धनम् ओमिति प्राश्य अनेन पुण्याह वाचन कर्मणा श्री परमेश्वरः प्रीयताम वरुणाय नमः। ओम यथास्थानमुद्वासयामि निर्विघ्नमः गणपतये नमः। यथास्थानमुद्वासयामि कुत आजाता कुत इयं वृष्टिः अर्वाग्देव अस्य विसर्जनाय। ओम यथास्थानम् उद्वासयामि। ओम श्री गणेशाय नमः। श्री गुरुभ्यो नमः। ओम स्वस्ति पूर्वोच्चरित एवं गुणविशेषण विशिष्टायां पुण्यायां पुण्यकाले महापुण्याशुभतिथौ ओम पूर्वोच्चरित संकल्पोक्त संपूर्ण शुभ फल प्राप्त्यर्थं विशेषतः लक्ष्मी नरसिंहस्वामी हवनांगतया विहितं ओम देवता सानिध्य प्राप्त्यर्थं कलशस्थापन पूजाराधनं करिष्ये। ओम अथ पीठदेवताभ्यो नमः। जलगंधाद्युपचार पूजां समर्पयामि। ओम नवशक्ति देवताभ्यो नमः। ओम विमलायै नमः। उत्कर्षिण्ये नमः। ज्ञानायै नमः। क्रियायै नमः। योगायै नमः। ब्राह्मे नमः। सत्यायै नमः। ईशानायै नमः। अनुग्रहायै नमः। नवशक्ति पूजां समर्पयामि। ओम द्वारदेवताभ्यो नमः। जलगंधाद्युपचार पूजां समर्पयामि। अथ मंटपाश्रितदेवताभ्यो नमः। जलगंधाद्युपचार पूजां समर्पयामि। ओम अथ कलशस्थापनं करिष्ये। ओम कलशस्य मुखे विष्णुः कंठे रुद्रसमाश्रितः मूले तत्र सोब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः कलशन्तु समाश्रिताः अत्र गायत्रे सावित्रे शान्तिः पुष्टिकरी तथा आयान्तु करिष्यमाणकार्यार्थं दुरितक्षयकारकाः सर्वे समुद्रासरितस्तीर्थानि जलदानदाः गंगे च यमुने चैव गोदावरी सरस्वते नर्मदा सिन्धु कावेरे कलशेऽस्मिन् सन्निधिं कुरु। ओम प्रथमतः वरुणदेवताभ्यो नमः। आवाहयिष्ये वरुणाय जलांगाय प्राचेताय स्वरूपिणे तस्मै वरुणराजाय पाशहस्ताय ते नमः। भूर्भुवस्सुरं सशक्ते साङ्ग सायुध सवाहन सपरिवार सर्वालंकार भूषिता श्री वरुणाय नमः। वरुणम् आवाहयामि स्थापयामि पूजयामि। भूर्भुवस्सुरं वरुणाय नमः। वरुणम् आवाहयामि वरुणाय नमः। लं पृथिव्यात्मने नमः। गन्धं कल्पयामि। हम आकाशात्मने नमः। पुष्पं कल्पयामि। यं वायुवात्मने नमः। धूपं कल्पयामि। रं तेजोमयात्मने नमः। दीपं कल्पयामि। अमृतात्मने नमः। नैवेद्यं कल्पयामि। पंचोपचार पूजां समर्पयामि। मया कृतया पूजा आराधनेन भगवान् वरुणः प्रीयताम्। पुनः कलशं दृष्ट्वा देवता भावयेत्। ओम गंगे च यमुने चैव गोदावरी सरस्वते ॐ नर्मदा सिन्धु कावेरे कलशेऽस्मिन् सन्निधिं कुरु। ओम अथ लक्ष्मी नरसिंहस्वामिने नमः। ओम ध्यानं करिष्ये। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। श्रीलक्ष्मी नरसिंहाय नमः। ॐ आधिव्याधि महाभीति महादुःख निवारक अपार करुणा सिन्धो दिव्यसिंह नमोऽस्तु ते। ॐ श्रीलक्ष्मी नरसिंहाय नमः। ॐ भूर्भुवस्सुरों सशक्ते साङ्ग सायुध सवाहना सपरिवार सर्वालङ्कार भूषिता श्रीलक्ष्मी नरसिंहाय नमः। आवाहयामि स्थापयामि पूजयामि। ॐ श्रीलक्ष्मी नरसिंहाय नमः। ॐ आवाहयामि स्थापयामि पूजयामि। श्रीलक्ष्मी नरसिंहाय नमः। अथ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। श्रीलक्ष्मी नरसिंहाय नमः। ध्यायामि षोडशोपचार पूजां करिष्ये। ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनं समर्पयामि। आवाहितदेवताभ्यो नमः। स्नानं करिष्ये। ॐ अथ लक्ष्मी नरसिंहाय नमः। ॐ अथ स्नानं करिष्ये। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः पदानि अतीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुरं गणादीं पूर्वमुच्चार्य वृणादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसदं तारेण रुद्धम् एतत्तव मनस्वरूपं कारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपं बिन्दुरुत्तररूपं नादसन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः चरद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते यत्पुरुषात् परम् एवं ध्यायित्यो नित्यं स योगी योगिनां वरः। ॐ नमो रातपते नमो गणपते नमः प्रमथपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरवरदमूर्तये नमः। एतदथर्वशीर्षं योधिते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रविञ्जानो पापो पापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकां मोक्षं च विन्दति। इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यम्यं काममधीते तन्तवनेन साधयेत् अनेन गणपतिं सिञ्चति स वा आग्ने भवति चतुर्थ्या मनश्चं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणविद्यान्विभेति कदाचनेति। यो दूर्वाङ्कुरे रजति स वै श्रवणोपमो भवति यो लाजे रजति स स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति साज्य समिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणाः सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्न आत्ममुच्यते महादोष आत्ममुच्यते महापाप आत्ममुच्यते महाप्रत्युवाय आत्ममुच्यते स सर्वविद्भवति स सर्वविद्भवति। या एवं वेद इत्युपनिषदं सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम हिरण्यवर्णाघरिणीं सुवर्णारजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्देयं गामश्वं पुरुषान्हम् अश्वपूर्वागुरथमद्याघस्तिनादः प्रबोधिनीं श्रियं देवीं पक्वये श्रीर्मा देवी जुषतां कांसो अस्मितां हिरण्यः प्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पक्वये श्रियं चन्द्रां प्रभासमिषसा ज्वलन्तीं श्रियं लोके देवजिष्ठामुदारां तां पद्मिनीमे शरणमहं प्रपद्ये अलक्ष्मीर्मे शतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं दधातु मे क्षुत्विपासामरां ज्येष्ठामलक्ष्मीनाशयाम्यहम् अभोतिम समृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां कृष्णीम् ईश्वरीगो सर्वभूतानां तामिह पक्वये श्रियम्। गन्धद्वारां दुराधर्षां नित्यपुष्टां कृष्णीम् ईश्वरीगो सर्वभूतानां तामिह पक्वये श्रियम्। मनस्सक्काममाकोतिं वाचः सत्यमशीमहि पशूनागुरूपमन्नस्य मयि श्रीश्रेयतां यशः कर्दमेनः प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु मे गृहे श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करणीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्त्यं च श्रीकामः जपेन् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुता स्वयं श्री ओम श्री लक्ष्मी नरसिंहाय नमः। स्नानं समर्पयामि। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। स्नानं समर्पयामि। स्नानानन्तरं पुनराचमनीयं समर्पयामि। यो वस्त्राणि पीवसावसात युवोरच्छिद्रामन्तवो सर्गा आह अवा आरतेन मित्र अस्त्रं समर्पयामि। गन्धद्वारां दुराधर्षां ईश्वरीगो सर्वभूतानां तामिह अपह्वये श्रियं गन्धं समर्पयामि। अक्षतां धवलाकारं शालीतण्डुलमिश्रिताम् अनन्ताय नमस्तुभ्यम् अक्षतां प्रतिगृह्यताम्। अर्चतः प्रार्चत प्रियमेधा सोऽर्चत अर्चन्त पुत्रकावतः पुरन्न दृष्णवर्चत। अक्षतां समर्पयामि। सुगन्धीनि सुपुष्पाणि माल्यानि विविधानि च सम्पादितानि रम्याणि पुष्पाणि प्रतिगृह्यतां। पुष्पाणि समर्पयामि। आयने ते परायणे दूर्वा आरोहन्तु पुष्पिणीः हृदांश पुण्डरीकाणि समुद्रस्य गृहाय मे। पुष्पाणि समर्पयामि। आवाहित श्री लक्ष्मी नरसिंहाय नमः। सकलोपचार पूजां समर्पयामि। नाम पूजाराधनं च करिष्ये। ओम नरसिंहाय नमः। नाम पूजाराधनं च करिष्ये। ओम नरसिंहाय नमः। ओम महासिंहाय नमः। दिव्यसिंहाय नमः। उग्रसिंहाय नमः। महादेवाय नमः। स्तंभजाय नमः। उग्रलोचनाय नमः। रौद्राय नमः। सर्वाद्भुताय नमः। श्रीमते नमः। योगानंदाय नमः। त्रिविक्रमाय नमः। हरियाय नमः। कोलाहलाय नमः। चक्रिणे नमः। विजयाय नमः। जयवर्धनाय नमः। पंचनामाय नमः। परब्रह्मणे नमः। अघोराय नमः। घोरविक्रमाय नमः। ज्वलन्मुखाय नमः। ज्वालामाल्याय नमः। महाज्वालाय नमः। महाप्रभुवाय नमः। अधोक्षजाय नमः। अक्षराय नमः। शर्वाय नमः। हनुमान्याय नमः। वरप्रदाय नमः। विश्वंभराय नमः। अद्भुताय नमः। भव्याय नमः। नटलाक्षाय नमः। सहस्राक्षाय नमः। धन्यरेक्षाय नमः। प्रतापाय नमः। महादंष्ट्रादाय नमः। प्राज्ञाय नमः। चण्डगोपनाय नमः। सदाशिवाय नमः। बलभद्राय नमः। सुभद्रकाय नमः। कराळाय नमः। कराळाय नमः। कर्त्रे नमः। सर्वोत्कृताय नमः। शिवकुमाराय नमः। त्रिलोकात्मनीशाय नमः। सर्वेश्वराय नमः। भवाय नमः। भैरवाडम्बराय नमः। दिव्याय नमः। अच्युताय नमः। कविमाधवाय नमः। चण्डविक्रमाय नमः। वेदत्रय प्रपूज्याय नमः। भगवते नमः। परमेश्वराय नमः। श्रीवत्साङ्काय नमः। श्रीनिवासाय नमः। जगद्व्यापिने नमः। जगन्माय नमः। विष्णवे नमः। पुरुषोत्तमाय नमः। लक्ष्मी नरसिंहस्वाम्याय नमः। नाम पूजाराधनं समर्पयामि। लक्ष्मी नरसिंहस्वामी नमः। अतः धूपदीपाराधनं च करिष्ये। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। धूरसि धूर्वधूर्वन्तं धूर्वतन्यो अस्मान् धूर्वति तन्धूर्वयं वयं धूर्वामः। धूपम् आघ्रापयामि। स्थापितदीपं दर्शयामि। ततो नैवेद्यं पुरतो निधाय। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। नैवेद्यार्थे पुरतस्थापित फलमहानैवेद्यं निवेदयामि नमः स्वाहा। ॐ प्राणाय स्वाहा, अं अपानाय स्वाहा, अं यानाय स्वाहा, अं उदानाय स्वाहा, समानाय स्वाहा। कृपया प्रतिगृह्यतां। मध्ये पानीयं समर्पयामि। समर्पित नैवेद्यं विसर्जयामि। पूगीफलसमायुक्तं नागवल्लीतलयुक्तं चूर्णं कर्पूरसंयुक्तं ताम्बूलं प्रतिगृह्यतां। मुखवासनार्थे ताम्बूलं निवेदयामि। पूजा सम्पूर्णार्थे सुवर्णपुष्पदक्षिणां समर्पयामि। अथ मङ्गलनीराजनं च करिष्ये। ॐ विश्वतश्चक्षुत विश्वतो मुख विश्वतो हस्तौत विश्वतस्पात् संबाहुभ्यां नमति सम्पदत्रयस्या पृथिवी जनयन् देव एकहं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं। महामङ्गलनीराजनं समर्पयामि। देवता रक्षां शिरसा गृह्णामि। ॐ हर नमः पार्वतीपतये हर हर महादेव। अथ प्रार्थनं च करिष्ये। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युर्नमाम्यहम्। आदिव्याधि महाभीति महादुःख निवारक अपार करुणा सिन्धो दिव्यसिंह नमोऽस्तु ते। प्रार्थनां समर्पयामि। ॐ कृतवर्तमानकालनाम व्यवहारिके विश्वावसनाम संवत्सरस्य दक्षिणायने शरदृतौ कार्तीकमासे शुक्ले पक्षे चतुर्दश्यां द्वासरः कुजवासरे मया कृतया आराधनेन आराधितदेवता प्रियन्ताम् अच्युतान् हनन्तान् गोविन्दान् भविष्णवे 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 नमः। ऋण रोगादिदारिद्र्य पापापस्मारमत्यव भय शोकमनस्ताप नश्यन्तु मम सर्वदा। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। अज्ञानाद्वा प्रमादाद्वा वैकल्यात् साधनस्य वा यन्यूनमतिरिक्तं च तत्सर्वं क्षन्तु मनसि। यस्य स्मृत्याचनामुक्तात्वा पूजा क्रियादिषु न्यूनं सम्पूर्णतां यात् सद्य वन्दे कायेन वाचं सेन्द्रियबुद्ध्यात्मोपदेशस्वात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ श्रीमद्विशाखबोधात् सूत्रां दृश्यां श्रद्धां मेधां सप्रज्ञां विद्यां बुद्धिं क्षेमनम् आयुष्यं तेज आरोग्यं देहि मे पुरुषोत्तम। जगदीश्वर प्रसीद प्रसादान् देहि सुप्रसादः अस्तु। मया कृतया आराधितदेवता अच्युतान्तनो विष्णवे नमः। विष्णवे नमः। विष्णु पूजा मध्ये सुरवर्णमन्त्रं प्रश्तादि नामत्र जपं कर्ष अच्युतान्तान् गोविन्दान् विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। ॐ श्री गणेशाय नमः। श्री गुरुभ्यो नमः। ॐ स्वस्ति पूर्वोच्चरित एवं गुणविशेषण विशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ ॐ हवनं कर्तुं स्थलशुद्ध्यर्थं त्याग्रेण स्थण्डिलो लेखनाख्यं कर्म करिष्ये। ॐ उद्धन्यमानं अस्या अमेध्यम् अपपाप्मानं यजमानस्य हन्तो शिवानः सन्तु प्रतिशश्चतस्रः शन्नो माता पृथिवी तोकसाता इति नवपदैः शन्नो देवीरविष्टय आपो भवन्तु वीतये शन्योरविस्रवन्तु नः इत्यवोक्ष्य ॐ देवस्य त्वा सवितुर्सवयेऽश्विनो ओर्बाहुभ्यां पूष्णो हस्ताभ्याम् ईशान्यादारभ्य ईशान्यपर्यन्तं स्तण्डिलं कृत्वा ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषे मतस्रुचो वेन आवह स बुध्निया उपमा अस्य विष्ठा सतश्च यो निमसतशैवः। नाके सुपर्णमुपयत्पतन्तकुं हृदा वेनन्तो अभ्यचक्षत्वा हिरण्यपक्षं वृणस्य दूतमस्य योनौ शकुनं भुरण्यं वा अप उपस्पृश्य आप्याय स्वतमे तुते विश्वतसुण्डिं भवावासङ्गथे यो रुद्रो अग्नव्यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवनाविवेश तस्मै रुद्राय नमो अस्तु। अप उपस्पृश्य इदं विष्णुर्विचक्रमे त्रेधा निदते पदं वा समूढमस्य वागुं सुरे इन्द्रं विश्वा अविवृतं समुद्रव्य च सङ्गिरः रथेदं रथीनां वाजानागुं सत्पतिपतिं शक्रमीशान्यान् निधाय मुष्ट्यादिभ्युक्ष्य नैऋत्यान् दिशि निरस्य अप उपस्पृश्य विरलमुष्ठ्यास्थण्डिलमभ्युक्ष्य यथोक्तं समृद्धं विधूमं वा सुवर्णादिपात्रद्वयेन सम्पुटीकृतं पत्न्या श्रोत्रियागारा स्वग्रहाद्वा आग्नेयां निहितमग्निम् ॐ देवस्य त्वा सवितुः प्रसवे एश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् ॐ अग्निं प्रतिष्ठापयामि इति आत्मायुं पाणिभ्यां सण्डिले प्रतिष्ठाप्य तत् पात्रं साक्षतजलमासिच्य प्रोक्षितकाष्ठानि अग्नौ निक्षिप्य आचम्य प्राणानायम्य देशकालौ संकीर्त्य भगवतो महापुरुषस्य विष्णोः विष्णोः विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः दक्षिणे पार्श्वे श्रीमद्गोदावर्याः दक्षिणे तीरे श्रीनामक्षेत्रे दण्डकारण्ये सख्यव्रते शालिवांशकाब्दे अस्मिन् वर्तमानकालव्यवहारिके विश्वावसुनाम संवत्सरस्य दक्षिणायने शरदृतौ कार्तीकमासे शुक्ले पक्षे अद्य चतुर्दश्यां तिथौ अद्य वासरः अद्य कुजवासरयुक्तायां शुभवारतिथि नक्षत्रयोकर्ण एवं पुण्यायां पुण्यकाले महापुण्य शुभतिथौ पूर्वोच्चरित संकल्पोक्त संपूर्ण शुभफलप्राप्त्यर्थं यजमानस्य उद्योगक्षेत्रे व्यवहारक्षेत्रे उद्यमक्षेत्रे व्यापारक्षेत्रे कृषिक्षेत्रे दिने दिने अभिवृद्धि प्राप्त्यर्थं स्थिर आरोग्य भाग्य प्राप्त्यर्थं यजमानस्य गृहे सुख शांति समृद्धि प्राप्त्यर्थं सकल कार्येषु विजय प्राप्त्यर्थं समस्त अभीष्ट कामना सिद्ध्यर्थं तद्विद्या सद्बुद्धि प्राप्त्यर्थं पूर्वोच्चरित संकल्पोक्त संपूर्ण शुभफल प्राप्त्यर्थं यथाशक्ति यथा ज्ञानेन ओम श्री लक्ष्मी नरसिंहस्वामी प्रीत्यर्थं ओम नव नरसिंहस्वामी सिद्धमंत्र हवनाख्यं कर्म करिष्ये तथा च महालक्ष्मी देवी अनुग्रह प्राप्त्यर्थं महालक्ष्मी हन्मंत्र हवनाख्यं कर्म करिष्ये। ओम संकल्पित होमः कर्म आपूर्विकं तन्त्रं चतस्रस्सामिदेन्यः अग्निशोमावाज्यभागो। ॐ अथ बलवर्धनो नामाग्निः लक्ष्मी नरसिंहो देवता चरुर्हविः श्रीलक्ष्मी नरसिंहस्वामिम् उग्रं वीरमिति मन्त्रेण समितोपायस आज्यद्रव्येण अष्टसङ्ख्याकाहुतिर्यक्षे। ॐ तथा च ॐ वज्रनखाय विद्महे इति मन्त्रेण पूर्वोक्तद्रव्येण अष्टसङ्ख्याकाहुतिर्यक्षे तथा च महालक्ष्मीश विद्महे इति मन्त्रेण ॐ अष्टसङ्ख्याका पूर्वोक्तद्रव्येण अष्टसङ्ख्याकाहुतिर्यक्षे तथा च श्रीसूक्तमन्त्रैः पूर्वोक्तद्रव्येण ॐ मन्त्रसङ्ख्याकाहुतिर्यक्षे तथा च ॐ नव नरसिंह सिद्धमन्त्रेण ॐ लक्ष्मी नरसिंहस्वामिं ॐ समितपायस आज्यद्रव्येण अष्टावर्तनेन यक्षे। ॐ अन्त्ये ब्रह्मार्पणमन्त्रेण ॐ अष्टवारं यक्षे अग्निस्विष्टकृतो अष्टसङ्ख्याकाहुतिर्यक्षे तथा च अग्निस्विष्टकृतो आज्यस्य मान्त्रणुक्यो देवताः एताङ्गदेवताः प्रधान देवताः शताः सर्वात्र सन्निहिताः सन्तु एवं साङ्गेन कर्मणा सद्यो यक्षे तदङ्गम् अन्वादानं करिष्ये। ॐ भूः ॐ भुवः ॐ सुवः ॐ जुष्टो दमूना अतिथिर्दुरोणे इमन्नो यज्ञोपयाः विद्वान् विश्वा अग्नेभियुजो विहत्याम् शत्रुयतामाभरा भोजनानि इत्युपस्थाय सजलेन हस्तेन प्रदक्षिणक्रमेण ईशान्यादारभ्य ईशान्यपर्यन्तं त्रिः परिसमूह्य त्रिः पर्युक्ष्य परिस्तृणाति। ॐ देवस्य त्वा सवितुः प्रसवे एश्विनो ओर्बाहुभ्यां पूष्णो हस्ताभ्यां पूर्वस्यां दिशि परिस्तृणामि। ॐ भूर्भुवस्सुवः दक्षिणायां दिशि परिस्तृणामि। ॐ उद्वयं तमसस्परिपश्यन्तो ज्योतिरुत्तरं देवं देवत्रा सूर्यमगन्म ज्योतिरुत्तमं परिस्तृणामि। ॐ अग्न आयाहि वीतये गृणानो हव्यदातये बर्हिषे परिस्तृणामि। पूर्वपश्चिमपरिस्तृणयोः उपरि कुर्यात् उत्तराग्रस्तयोरथः। अथ प्रोक्षणीपात्रम् उत्तानं कृत्वा तस्मिन् उदगग्रे पवित्रे निधाय ॐ अप आनीय अङ्गुष्ठोपकनिष्ठिकाभ्यां पवित्रे उपसङ्गृह्य। त्रिरुत्पूय अद्भिरेव अपस्त्रिः प्रोक्ष्य पात्राण्युत्थानानि कृत्वा ॐ त्रिः सर्वाभिः प्रोक्ष्य ॐ देवस्य त्वा सवितुः प्रसवे एष्विनोर् बाहुभ्यां पूष्णोस्ताभ्यां श्रीलक्ष्मीनरसिंहाय जुष्टनिर्वपामि। ॐ देवस्य त्वा सवितुः प्रसवे एष्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां लक्ष्मीनरसिंहाय जुष्टनिर्वपामि। ॐ देवस्य त्वा सवितुः प्रसवे एष्विनोर्बाहुभ्यां पूष्णोहस्ताभ्यां लक्ष्मीनरसिंहाय नमः जुष्टनिर्वपामि। तूष्णीं चतुर्थम्। ॐ देवस्य त्वा सवितुर्वे एष्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां लक्ष्मीनरसिंहायुष्टं प्रोक्षामि प्रोक्षामि प्रोक्षामि। उत्तरत आसाद्य अथ आज्यं विलीनमपि अग्नौ अधिश्रित्य ॐ उदीचोऽङ्गारान् परिस्तरणात् बहिः उदङ् निरूह्य तेषु आज्यपात्रमधिश्रित्य ॐ अभिद्योतन कुशद्वयेन अभिद्योत्य ॐ अप उपस्पृश्य ॐ अप उपस्पृश्य अङ्गुषमात्रं द्वे दर्भाग्रे प्रच्छिद्य प्रक्षाल्य आज्ये प्रत्यस्य पुनस्तेनैव कुशद्वयेन ॐ पुनरभिद्योत्य अन्येन कुशद्वयेन चरुणा सह आज्यं त्रिः पर्यग्निकृत्वा आज्यपात्रं वर्त्म कुर्वन् उदगुद्वास्य प्रत्योह्याङ्गारान् अथैनदाज्यमुदीचीनाग्राभ्यां पवित्राभ्याम् उत्तानाभ्यां पाणिभ्याम् अङ्गुष्ठोपकनिष्ठिकाभ्याम् ॐ पुरस्तान्नीत्वा पश्चादानीय पुनः पवित्रे उद्धरते। एवं त्रिरुत्पूय विसृस्य पवित्रे अद्भिः सग्स्पृश्य अग्नावनुप्रहरते। अथ दक्षिणहस्तेन स्रुवं दर्वीं मेक्षणं च गृहीत्वा सव्येन चतुरो दर्भांश्चादाय सहैवाग्नौ प्रतितप्य दक्षिणहस्ते तान् दर्भान् आवेष्ट्य तदग्रैः स्रुवाग्रमन्तरतः प्रागपवर्गं त्रिस्समृज्य प्रत्यग्विलन्य गृहीत्वा बाह्यतः प्रत्यगपवर्गं त्रिस्समृज्य ततः प्रत्यग्दण्डं गृहीत्वा दर्भमूलैर्दण्डमधस्तात् प्रत्यगपवर्गम् उपरिष्टात् प्रागपवर्गं च त्रिस्त्रिस्समृज्याद्भ्यः सग्स्पृशाग्नावनुप्रहरते। अथ आत्मनोऽग्रतो भुवं प्रोक्ष्य तत्र बर्हिः सन्नहनं प्रागुदगग्रं प्रसार्य तस्मिन् बर्हिस्तीर्त्वा आज्यस्थालेन्निधाय तस्यां स्रुवं तदुत्तरतसृचं दर्वीं चरुस्ताल्यां मेक्षणं चेति निदधाते। ततस्रुवेण चरुमभिगार्य उदञ्च मुद्वास्य अग्न्याज्योर्मध्ये नीत्वा आज्यात् दक्षिणतो बर्हिषासाद्य प्रतिष्ठितम् अभिगारयते। ॐ स्वाहा जुषस्वनः समिधमग्ने अद्य शोचा बृहद्य शतं धूममृण्वन् उपस्पृश दिव्यपुंसा नस्तूपैसं रश्मिभिस्ततनः सूर्यस्य। ॐ अदितेऽनुमन्यस्व ॐ अनुमतेऽनुमन्यस्व ॐ सरस्वतेऽनुमन्यस्व ॐ देवसवितः प्रसुव ॐ अग्नये नमः ॐ जातवेदसे नमः ॐ सहोजसे नमः अजिराप्रभवे नमः वैश्वानराय नमः नर्यापसे नमः पंक्तिरातसे नमः विसर्पिणे नमः मध्ये श्री यज्ञेश्वराय नमः। ॐ अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णवर्णममलं समिद्धं विश्वतो मुखम् इति अग्निं प्रणम्य ॐ चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य। त्रिधा बद्धो वृषभोरोरवेति महो देवो मर्त्यागुम् आविवेश ॐ स्वाहा। इतीद्मं उत्वा प्रजापतिं मनसा ध्यात्वा अग्नय इदन्नवम ॐ भू स्वाहा। अग्नय इदन्नवम ॐ भुवः स्वाहा। वायव इदन्नवम ॐ सुवः स्वाहा। सूर्याय इदन्नवम ॐ भूर्भुवः स्वाहा। प्रजापतय इदन्नवम अथ चरुत्सेकप्रायुषितं करिष्ये ॐ अग्नये स्वाहा। ॐ यमाय स्वाहा। ॐ सोमाय स्वाहा। ॐ वरुणाय स्वाहा। ॐ भू स्वाहा। ॐ भुवः स्वाहा। ॐ सुवः स्वाहा। ॐ भूर्भुवः स्वाहा। ॐ अथ चरुत्सेकप्रायशितं करिष्ये ॐ अथ आज्येन चरुमाप्यायेते आप्याय स्वसमेतुते विश्वतसोर्णिं भव वाजस्य संगते सन्तेपया गुंसन्तु वाजा संवृष्णयान्यपिमातिशाहः आप्यायमानो अमृताय सोमदेश्रवागुस्युतमानुषद्वाभ्यामाप्याय ॐ यन्म आत्मनो मिन्द भूतग्रह अर्जातवेदा विचर्षणे स्वाहा। अग्नये जातवेस विचर्षणे दण्डवम ॐ पुनरग्निश्चक्षुरुदात्मरेन्द्रो बृहस्पते पुनर्मेश्वना युवञ्चक्षुरासत्तमक्षो स्वाहा। अग्नेन्द्र बृहस्पत्यश्वेभ्य इदन्नमम ॐ स्रुवेण द्रव्यामुपस्थेर्य चरोः मेक्षणेन चरुमालोड्य अङ्गुणमात्रं पूर्वार्धादवदाय अपरार्धादवद्यते अभिघारयते प्रत्यनक्ते पुरस्तास्रुवाहुतिं हुत्वा ॐ अथ लक्ष्मी नरसिंहस्वामी प्रीत्यर्थे हवने विनियोगः। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। लक्ष्मी नरसिंहाय इदन्नवम वरिष्ठा स्रुवाहुतिं हुत्वा या या लक्ष्मणदेवता ता सर्वात्र सन्निहिता सन्तु पूयमानद्रव्यं तत्तद्दैवत्यमस्तु इदं नमः। ॐ श्री लक्ष्मी नरसिंहस्वामी प्रीत्यर्थे हवने विनियोगः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। श्रीलक्ष्मी नरसिंहाय इदं नमः। ॐ अथ समिद्रव्येण हवने विनियोगः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। लक्ष्मी नरसिंहाय इदन्नमः। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम श्री महालक्ष्म्या इदं नमः। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह स्वाहा। ओम तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं स्वाहा। ओम अश्वपूर्वां रथमद्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीरोतां स्वाहा। ओम कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मवर्णां तामिहोपह्वये श्रियं स्वाहा। ओम चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेन शतां त्वां वृणे स्वाहा। ओम आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी स्वाहा। ओम उपैतु मां देवसखः कीर्तिश्चमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे स्वाहा। ओम क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् स्वाहा। ओम गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं स्वाहा। ओम मनसः काममाकूतिं वाचः सत्यमशीमहे पशूनां रूपमनस्य मयि श्रेषयतां यश स्वाहा। ओम कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्मालिनीं स्वाहा। ओम आपसृजन्तु सिग्धानिं चिक्लीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले स्वाहा। ओम आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह स्वाहा। ओम आर्द्रां यः करिणीं मिष्टिं सुवर्णां हेममालिनीं जातवेदो आवह स्वाहा। ओम तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम श्री महालक्ष्म्या इदं नमः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह स्वाहा। तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं स्वाहा। अश्वपूर्वां रथमद्यामस्तिनाथ प्रबोधिनीं मुपह्वये श्रीर्मा देवीरोतां स्वाहा। कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं स्वाहा। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेन शतां त्वां वृणे स्वाहा। वर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः स्वाहा। उपैतु मां देवसखः कीर्तिश्चमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे स्वाहा। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् स्वाहा। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं स्वाहा। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे न शतां त्वां वृणे स्वाहा। आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी स्वाहा। उपैतु मां देवसखः कीर्तिश्रवणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे स्वाहा। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् स्वाहा। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं स्वाहा। मनसः काममाकूतिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य मयि श्रेषयतां यश स्वाहा। कर्दमेन प्रजा भूता मयि सम्भव कर्दम प्रियं वासय मे कुले मातरं पद्मालिनीं स्वाहा। आपसृजन्तु सिद्धानीं चिक्ली तव समे गृहे च देवीं मातरं श्रियं वासय मे कुले स्वाहा। ॐ आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह स्वाहा। ॐ आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं हिरण्मयीं लक्ष्मीं जातवेदो म आवह स्वाहा। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं स्वाहा। यशुचिः प्रयतो भूत्वा जुहुजादाजमन्वहं महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। श्रीमहालक्ष्म्या इदं नमः। अथ नवनरसिंहस्वामी सिद्धमन्त्रेण हवने विनियोगः। ॐ हिरण्यस्तंभ संभूति प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकार हारिसिंहाय मंगलम स्वाहा। ओम वार्जितावारितभयैः वाणीपतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्निहिरण्याक्षात् नंसिंहाय मंगलम स्वाहा। ओम गोभू हिरण्य निर्विण्णा गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वीशा भावना भावितात्मने अक्षयतीरतीरस्था भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्जा चित्रभानुस्वरूपिणे वेदादिखरस्थाय योगानंदाय मंगलम स्वाहा। ओम हा हा हूह्वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकार हारिसिंहाय मंगलम स्वाहा। ओम वार्जितावारितवैः वाणीपतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने दंष्टसिंहाय मंगलम स्वाहा। ओम निर्वण्या गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीशा भावना भावितात्मने अक्षयतीरतीरस्था भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्जा चित्रभानुस्वरूपिणे वेदादिगपुरस्थाय योगानंदाय मंगलम स्वाहा। ओम हा हा हूह्वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकार हारिसिंहाय मंगलम स्वाहा। ओम वार्जितावारितवयैः वाणीपतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मंगलम स्वाहा। वराहकुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्टसिंहाय मंगलम स्वाहा। ओम गोहिरण्य निर्विण्णा गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वीशा भावना भावितात्मने अक्षयतीरतीरस्था भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्जा चित्रभानुस्वरूपिणे वेदादिकपुरस्थाय योगानंदाय मंगलम स्वाहा। ओम हा हा हूह्वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकारा हारिसिंहाय मंगलम स्वाहा। ओम वार्जिता वारितवये वाणी पतिमुखै सुरैः महिताय महोदारा मालोलायस्तु मंगलम स्वाहा। ओम वराकुंडे मेदिने दन्तलग्ने हिरण्याक्ष दंशसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षय्य तीर तीरस्स भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिक पुरस्ताय योगानंदाय मंगलम स्वाहा। ओम हा हा हुह्वाक्य गंधर्व नृत्य गीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम। ओम भारद्वाज महायोगे महापातक हारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्य संभूते प्रख्यात परमात्मने प्रह्लादाति मुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकारा हारिसिंहाय मंगलम स्वाहा। ओम वार्जिता वारितवयेः वाणी पतिमुखै सुरैः महिताय महोदारा मालोलायस्तु मंगलम स्वाहा। ओम वराह कुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम। ओम गोभू हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षय तीर तीरस्थ भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिक पुरस्ताय योगानंदाय मंगलम स्वाहा। ओम हा हा हूपाख्य गंधर्व नृत्य गीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। भारद्वाज महायोगे महापातक हारिणे पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकारा हारिसिंहाय मंगलम स्वाहा। ओम वार्जिता वारितवयेः वाणी पतिमुखै सुरैः महिताय महोदारा मालोलायस्तु मंगलम स्वाहा। ओम वराह कुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षय तीर तीरस्थ भार्गवायास्तु मंगलम स्वाहा। चित्रभानुस्वरूपिणे वेदादिक पुरस्ताय योगानंदाय मंगलम स्वाहा। हुह्वाख्य गंधर्व नृत्य गीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातक हारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने नारसिंहाय मंगलम स्वाहा। गजकुंड सरस्तटे काराहारिसिंहाय मंगलम स्वाहा। वाणी पतिमुखै सुरैः कारामालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने नृसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षय तीर तीरस्थ भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादि पुरस्ताय योगानंदाय मंगलम स्वाहा। ओम हा हा हुह्वाख्य गंधर्व नृत्य गीत हृतात्मने भवहन्तु तटच्छत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातक हारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्य संभूते प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकारा हारिसिंहाय मंगलम। ओम वार्जिता वारितवयेः वाणी पतिमुखै सुरैः महिताय महोदारा मालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वीश भावना भावितात्मने अक्षयतिरतिरस्ता भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिपुरस्ताय योगानंदाय मंगलम स्वाहा। ओम हा हा हू वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटछत्र वटसिंहाय मंगलम। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम श्री लक्ष्मी नरसिंहाय इदं नमः। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने करल्हारदारिमुषे ज्वाला नरसिंहाय मंगलम स्वाहा। ओम गरुडाद्रिगुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकाराहारि सिंहाय मंगलम स्वाहा। ओम वार्जिता वारितवयैः वाणी पतिमुखैः सुरैः महोदरमालोलायस्तु मंगलम स्वाहा। वराहकुंडे मेदिनये वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोविलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वी च भावना भावितात्मने अक्षयतिरतिरस्ता भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगपुरस्ताय योगानंदाय मंगलम स्वाहा। ओम हा हा हू वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटछत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातकनानिने तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे अहंकाराहारि सिंहाय मंगलम स्वाहा। ओम आलोल वार्जितावारितवैः वाणी पतिमुखैसुरैः महीताय महोदार मालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाख्य तपस्वीश भावना भावितात्मने अक्षयतिरतिरस्ता भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगपुरस्थाय योगानंदाय मंगलम स्वाहा। ओम हा हा हू वाक्य गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटछत्र वटसिंहाय मंगलम स्वाहा। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकाराहारि सिंहाय मंगलम स्वाहा। ओम वार्जितावारितवयैः वाणी पतिमुखैः सुरैः महीताय महोदारामालोलायास्तु मंगलम स्वाहा। ओम वार्जितावारितवयैः वाणी पतिमुखैः सुरैः महीताय महोदारामालोलायास्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने नौष्टसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीरा रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वीश भावना भावितात्मने अक्षयतिरतिरस्ता भार्गवायास्तु मंगलम स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिगपुरस्ताय योगानंदाय मंगलम स्वाहा। गंधर्व नृत्यगीत हृतात्मने भवहन्तु तटछत्र वटसिंहाय मंगलम स्वाहा। महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मंगलम स्वाहा। ओम हिरण्यस्तंभ संभूते प्रख्यात परमात्मने प्रह्लादार्ति मुषे ज्वाला नारसिंहाय मंगलम स्वाहा। ओम गरुडाद्रि गुहागेहे गजकुंड सरस्तटे हिरण्यस्ताण्डवहंकाराहारि सिंहाय मंगलम स्वाहा। ओम वार्जितावारितवयैः वाणी पतिमुखैः सुरैः महीताय महोदारामालोलायस्तु मंगलम स्वाहा। ओम वराहकुंडे मेदिनै वराहार्थप्रदायिने दन्तलग्न हिरण्याक्ष दंष्ट्रसिंहाय मंगलम स्वाहा। ओम गोभो हिरण्य निर्विण्ण गोभिलज्ञानदायिने प्रभञ्जन शुनासीर रञ्जकायास्तु मंगलम स्वाहा। ओम भार्गवाक्य तपस्वीश भावना भावितात्मने अक्षयतीरतीरस्थ भार्गवायास्तु मङ्गलं स्वाहा। ओम चतुरानन चेतोब्ज चित्रभानुस्वरूपिणे वेदादिहरस्थाय योगानन्दाय मङ्गलं स्वाहा। ओम हा हा हूह्वाक्य गन्धर्व नृत्यगीतहृतात्मने भवहन्तु तटछत्र वटसिंहाय मङ्गलं स्वाहा। ओम भारद्वाज महायोगे महापातकहारिणे तापनीय रहस्यार्थ पावनायास्तु मङ्गलं स्वाहा। श्रीलक्ष्मी नरसिंहाय इदं नमः। ओम अथ सर्वेण द्रव्यामुपस्तीर्य। ओम सर्वेण द्रव्यामुपस्तीर्य चरोः अथ पूर्वाज्य अपराज्ये विनियोगः। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं स्वाहा। नृसिंहं भीषणं भद्रं मृत्यु मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्यु मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्यु मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्यु मृत्युं नमाम्यहं स्वाहा। ओम श्री लक्ष्मी नरसिंहाय इदं नमः। ओम श्रुवेण द्रव्यामुपस्तीर्य। ओम चरोः उत्तरार्धात् बिल्वफलप्रमाणं स्विष्टकृतमवदाय विरभिगार्य मेक्षणेन सह अन्तःपरिधौ निधाय आज्याहुतिरुपजुहोति। ओम आज्याहुतिरुपजुहोति। ओम श्री लक्ष्मी नरसिंहाय नमः। ओम श्री लक्ष्मी नरसिंहाय नमः। ध्रुवेण द्रव्यामुपस्तीर्य। ओम भूस्वाहा अग्नये नमः। ओम भुवः स्वाहा वायुः नमः स्वः स्वाहा सूर्यं भूर्भुवः स्वाहा प्रजापतय इदं नमः। ओम पुरस्तात् सर्वाहुतिं हुत्वा अग्नये स्विष्टकृते स्वाहा। अग्नये स्विष्टकृत इदं नमः। वरिष्ठा सर्वाहुतिं हुत्वा मेक्षणमग्नौ प्रहृत्य अस्मिन् होमध्ये द्रव्यहविर्मन्त्रसंस्कारणं न्यूनातिरिक्तप्रायश्चित्त आज्याहुतिर्होष्ये। ओम मनोज्योतिर्जुषतामाज्यं विच्छिन्नं यज्ञगुं समिमं दधातु या इष्टा उषसो निम्रचश्च ताः सन्ददामि हविषा घृतेन स्वाहा। मनसे ज्योतिष इदं नमः। ओम अयाश्चाग्ने सनभिषस्तेष सत्त्वमितमया असे अयसा मनसा धृतो यसा हव्यमुषे यानो देहे भेषजग् स्वाहा। अग्नये अयस इदं नमः। यदस्मिन् कर्मण्यन्तरगामन्तरतः क्रमतो वा अनयाहुत्या तच्छमयां सर्वं तृप्यन्तु देवा वृषन्तु हविषा घृतेन स्वाहा। देवेभ्य इदं नमः। ओम स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु स्वाहा। तारिक्षारिष्टमे बृहस्पतये नमः। ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। सवित्र इदं नमः। ओम यन्म आत्मनो मिन्द भूदग्रह अर्जातवेदा विचर्षणि स्वाहा। अग्नये जातवेस विचर्षणि नमः। ओम पुनरग्निश्चक्षुरुदात्पुरेन्द्रो बृहस्पतिः पुनर्मेषुना युवञ्चक्षुरादत्तमक्षो स्वाहा। अग्निर्बृहस्पत्यश्वेभ्य इदं नमः। ओम भू स्वाहा अग्नये नमः। ओम भुवः स्वाहा वायवे नमः सुवः स्वाहा सूर्याय नमः भूर्भुवः स्वाहा प्रजापतय इदं नमः। ओम अथ यदस्य कर्मणोत्यरीरिचञ्जद्वान्यो नमिह कर्म अग्निष्टस्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकुं सौतं करोतु मेऽग्नये स्विष्टकृते सुहुत उत आहुतेनाङ्कामानागुं समर्पयित्रे स्वाहा। अग्नये स्विष्टकृत इदं नमः। ओम प्रागादिस्थित परिस्तरण दर्भान्न आदाय आज्यस्थाल्यां प्रस्तरवतो अग्र मध्य मूलान्यक्त्वा बर्हिरेकं पृथक्कृत्य अग्रादारभ्य। मूलं प्राञ्चं दाहयन्नेव प्रासेत् पृथक् कृतमेव तथैव प्रास्य तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञमदैवी स्वस्तिरस्वन स्वाहा स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु हेषं शन्नो अस्तु द्विपदे शञ्चतुष्पदे स्वाहा सर्वप्रायश्चितं करिष्ये ओं भूर्भुवस्सु स्वाहा प्रजापतय इदन्न मम ओं पूर्णाहुत्यांग यज्ञेश्वर पूजां करिष्ये वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात्। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि स्नानं समर्पयामि स्नानानन्तर पुनराचमनं समर्पयामि वस्त्रं समर्पयामि आभरणं समर्पयामि गन्धं समर्पयामि अक्षतान् धवलाकारान् शालीतण्डुलमिश्रितान् अनन्ताय नमस्तुभ्यम् अक्षताः प्रतिगृह्यताम् अक्षतान् समर्पयामि सुगन्धीनि सुपुष्पाणि माल्यानि विविधानि च सम्पादितानि रम्याणि पुष्पाणि प्रतिगृह्यतां पुष्पाणि समर्पयामि। अथ नाम पूजाराधनं च करिष्ये। अग्नये नमः जातवेसे नमः सहोजसे नमः शिरावनमः विश्वानराय नमः नर्यापसे नमः ग्रासे नमः विसर्पिणे नमः मध्ये श्री यज्ञेश्वराय नमः। नाम पूजाराधनं समर्पयामि। अथ पूर्णाहुतिः। ओम इदं फलं मया देवा संग्रहाण हुताशना तेन मे सफला वाप्तिः भवेज्जन्मनि जन्मनि। ओम याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूता तानो मुञ्चन्त्वगुं हसः स्वाहा। ओम ओषधयः संवदन्ते सोमेन सह राज्ञा करोति ब्राह्मणस्तगुं राजन् पारयामसे स्वाहा। ओम मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमतिथिं जनानाम् आसन्नापात्रं जनयन्त देवा स्वाहा। मूर्धाग्नय इदन्न मम। ओम सप्तते अग्नय समिधः सप्त जिह्वा सप्त ऋषयः सप्तधाव प्रियाणि सप्तहोत्रा सप्तधात्वा यन्ति सप्तयो नीरापृणस्वा घृतेन स्वाहा। अग्नये सप्तवत इदन्न मम। ओम पुनस्त्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणो सनीथ यज्ञयेः घृतेन त्वं तनवो वर्धयस्व सत्या सन्तु यजमानस्य कामा स्वाहा। वसुनीथाय इदन्न मम। ओम वज्रनखा विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। क्षेत्रस्य पतिना वयगुं हितेनैव जयामसे कामश्वं पोषयित्वासनो मृडातीदृशे स्वाहा। वास्तो ओष्पते प्रतिजानी ह्यस्मां स्वावेशो अनमीवो भवानः यत्त्वेमहे प्रतितन्नो स्वशन्न एतुदिपदे शञ्चतुष्पदे स्वाहा। ओम यज्ञ यज्ञं गच्छ यज्ञपतिं गच्छ स्वान्योनिं गच्छ स्वाहैषते यज्ञो यज्ञपते सहसो उक्तवाकः स्वाहा। देवा गातुवितो गातुं वित्वा गातुवितमनसस्पत इमन्नो देव देवेषु यज्ञग् स्वाहा वाच स्वाहा वातेधा स्वाहा। देवेभ्यो गातुविद्भ्यो यज्ञाय परमात्मन इदन्न मम। ओम पूर्णाहुतिमुत्तमां जुहोते सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोते अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। पूर्णाहुतिकालः सुमुहूर्तमस्तु भवन्तो ओ ब्रुवन्तो पूर्णाहुतिकालः सुमुहूर्तो अस्तु। ओम नमः पार्वतीपतये हर हर महादेव। लक्ष्मी नरसिंह स्वामी महाराज की जय। महामंगल नीराजनं करिष्ये। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् संबाहुभ्यां नमति संपतत्रैर्द्यावा पृथिवी जनयन् देव एकः। मंगलनीराजनम्। ओम ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। नर्यप्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जनिष्यमाणां च अमृते सत्ये प्रतिष्ठिताम् अवाहितदेवताभ्यो नमः। मंगलनीराजनं समर्पयामि। देवता रक्षां शिरसा गृह्णामि। ओम लक्ष्मी नरसिंह स्वामी महाराज की जय। लक्ष्मी नरसिंहाय नमः। प्रार्थनं च करिष्ये। ओम उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भेषणं भद्रं मृत्युं नमाम्यहम्। ओम लक्ष्मी नरसिंहाय नमः। ओम आदिव्याधि महाभीति महादुःख निवारक अपार करुणा सिंधो दिव्य सिंह नमोस्तुते। ओम वज्रनखाय विद्महे तीक्ष्णदग्ष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि, प्रार्थनां समर्पयामि। ओम कृतवर्तमान काल व्यवहारिके ओम यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम। ओम प्रदक्षिण नमस्कारां समर्पयामि। बलिद्रुताभ्यो नमः, ब्रुवन्तो बलिद्रुताभ्यो नमः। तृप्तिरस्तु स्वाहा। जुषस्वन समिधमग्नेद्यशोचा बृहद्यजतं धूममृण्वन् उपस्पृश दिव्यपुंसानसूपैसं रश्मिभ्यस्ततनः सूर्यस्य अजितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितः प्रासावीः समिधमादाय उपतिष्ठते। ओम यत्ते अग्ने तेजस्तेनाहं तेजस्वी भूयासम, यत्ते अग्ने वर्चस्तेनाहं वर्चस्वी भूयासम, यत्ते अग्ने हरस्तेन वरस्वी भूयासम। मयि मेधामयि प्रजामयि अग्निस्ते दधातु, मयि मेधामयि प्रजामयि इन्द्र इन्द्रियं दधातु, मयि मेधामयि प्रजां मयि सूर्यो भ्राजो दधातु। मानस्तोकेतनये मान आयुष्मानो गोष्मानो अश्वेश्वरीर्षः वीरान् मातरोभिधीर्सोवधीरविष्मन्तो नमसा विधेमते। प्राग्वा उदग्वा हुतवस्मन् ग्रहीत्वा ओजोसुतललाटे सहोऽसुतिकण्ठे बलमसि दक्षिणबाहुमूले भ्राजोऽसुतिकण्ठपृष्ठे भीमानां धामसुनाभूष्णहृदये सर्वमसि सर्वायुर्विभुरमिति शिरसि धारयित्वा। ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ अवायितवताभ्यो नमः। मनसोभीष्ट प्रार्थनां समर्पयामि। कृतवर्तमानकालव्यवहारिके विश्वावसुनाम संवत्सरस्य दक्षिणायने चतुर्थकार्तिकमासे शुक्ले पक्षे अद्य त्रयोदशचतुर्दश्यां तिथौ अद्य वासरः भुजवासरे प्रातःकालादिमाध्याह्नकालव्रतमया कृतया शक्ति लक्ष्मी नरसिंहस्वामी हवनकर्मणा श्री परमेश्वरः प्रीयतां पूजा मध्ये होमध्ये सर्वमन्त्रलोकप्रायशितार्थं नामत्रयं करिष्याच्युतानं तन्मः गोविन्दाय नमः विष्णवे नमः विष्णवे नमः विष्णवे नमः। श्रीमद्देवशाकभूदानि सूत्रनाथकाश्यपावसरं प्रमोद शर्मा अहमस्मि अम्बोऽभिवादये प्रार्थये स्वस्ति। श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेज आरोग्यं देहि मे पुरुषोत्तम प्रसीद प्रसादां देहि सुप्रसादः अस्तु। कुङ्कुममपि स्वीकृत्य ॐ श्री लक्ष्मी नरसिंहाय नमः। प्रसीद प्रसादां देहि सुप्रसादः अस्तु। श्री लक्ष्मी नरसिंहाय नमः। प्रसीद प्रसादां देहि सुप्रसादः अस्तु। ॐ आभिर्गेर्भिर्यदतो न ऊनमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूषवाजुरते स्याम ब्रह्म प्रावादिश्वतनो माहासीत्। ॐ शान्तिः शान्तिः शान्तिः। प्रमादात् कुर्वतां कर्म प्रचलेताध्वरेषु एतद्विष्णो स्मरणादेव सम्पूर्णं स्यादिति श्रुतिः। विष्णवे नमः विष्णवे नमः विष्णवे नमः। गच्छ गच्छ सुरश्रेष्ठ स्वस्थानं पुरुषोत्तम यत्र ब्रह्मा देवदेवः तत्र गच्छ उताशनौतान्ते यज्ञेश्वराय नमः। यथा स्थानमुद्वासयामि कुत आजात कुत इन्द्रियर्वाग्देव अस्य विसर्जनाय यज्ञेश्वराय नमः। यथा स्थानमुद्वासयामि धर्मान्ते दुराचम्य विष्णुस्मरणं कुर्यात्। विष्णवे नमः विष्णवे नमः विष्णवे नमः।